ఇది ఒక వినమ్ర స్తోత్రం. विदिताखिलशास्त्रसुधाजलधे महितोपनिषत्कथितार्थनिधे हृदये कलये विमलं चरणं भवशङ्करदेशिक मे शरणम्। करुणावरुणालय पालय मां भवसागरदुःखविदूनहृदम्। रचयाखिलदर्शनतत्त्वविदं भवशङ्करदेशिक मे शरणम्। भवता जनता सुहिता भविता निजबोधविचारणचारुमते कलयेश्वर जीवविवेकविदं भवशङ्करदेशिक मे शरणम्। भव एव भवानिति मे नितरां समजायत चेतसि कौतुकिता मम वारय मोहमहाजलधिं भवशङ्करदेशिक मे शरणम्। सुकृतेऽधिकृते बहुधा भवतो भविता समदर्शनलालसता अतिदीनमिमं परिपालय मां भवशङ्करदेशिक मे शरणम्। जगतीमवितुं कलिताकृतयो विचरन्ति महामहसच्चलता आहिमांशुरिवात्र विभासि गुरो भवशङ्करदेशिक मे शरणम्। गुरुपुङ्गवपुङ्गवकेतनते समतामयतां न हि कोऽपि सुधीः शरणागतवत्सलतत्त्वनिधे भवशङ्करदेशिक मे शरणम्। विदिता न मया विशदैककला न च किञ्चन काञ्चनमस्ति गुरो द्रुतमेव विधेहि कृपां सहजां भवशङ्करदेशिक मे शरणम्। भवशङ्करदेशिक मे शरणम्। भवशङ्करदेशिक मे शरणम्।